अष्टाविंशः सर्गः। स एवं ब्रुवतीं सीतां धर्मज्ञां धर्मवत्सलः न नेतुं कुरुते बुद्धिं वने दुःखाणि चिन्तयन् सान्त्वयित्वा ततस्तां तु बाष्पदूषितलोचनां निवर्तनार्थे धर्मात्मा वाक्यमेतदुवाचः सीते माकुलीनासि धर्मे च निरता सदा इहाचरस्वधर्मं त्वं यथा मे मनसस्सुखं सीते यथा त्वां वक्ष्यामि तथा कार्यं त्वया बले वने दोषा हि बहवो वसतस्तान्निबोध मे सीते विमुच्यतामेषा वनवासकृतामतिः बहुदोषं हि कान्तारं वनमित्यभिधीयते हितबुद्ध्या खलु वचो मयैतदभिधीयते सदा सुखं न जानामि दुःखमेव सदा वनं गिरिनिर्झरसम्भूता गिरिनिर्दरिवासिनां सिंहानां निनदा दुःखाः श्रोतुं दुःखमतो वनम् क्रीडमानाश्च विस्रब्धा था शून्ये तथा मृगाः दृष्ट्वा समभिवर्तन्ते सीते दुःखमतो वनं सग्राहा सरितश्चैव पङ्कवत्यस्तु दुस्तराः मत्तैरपि गजैर्नित्यम् अथो दुःखतरं वनम् लताकण्टकसङ्कीर्णाः कृकवाकूपनादिताः निरपाश्च सुदुःखाश्च मार्गा दुःखमतो वनं सुप्यते पर्णशय्यासु स्वयं भग्नासु भूतले रात्रिषु श्रमकिन्नेन तस्माद्दुःखमतो वनम् अहोरात्रं च सन्तोषः कर्तव्यो नियतात्मना फलैर्वृक्षावपतितैः सीते दुःखमतो वनम् उपवासश्च कर्तव्यो यथा प्राणेन मैथिली जटाभारश्च कर्तव्यो वल्कलाम्बरधारणम् देवतानां पितॄणां च कर्तव्यं विधिपूर्वकं प्राप्तानामतिथीनां च नित्यश प्रतिपूजनं कार्यस्त्रीरभिषेकश्च काले काले च नित्यशः चरतां नियमेनैव तस्माद्दुःखतरं वनम् उपहारश्च कर्तव्यः कुसुमैः स्वयमाहृतैः आर्षेण विधिना वेद्यां सीते दुःखमतो वनं यथा लब्धेन कर्तव्यः सन्तोषस्तेन मैथिली यताहारैर्वनचरैः सीते दुःखमतो वनम् अतीव बातस्तिमिरं बुभुक्षा चाति नित्यशः भयानि च महान्त्यत्र ततो दुःखतरं वनम् सरीसृपाश्च बहवो बहुरूपाश्च भामिनि चरन्ति पथि ते दर्पात्ततो दुःखतरं वनं नदी निलयना सर्पा
नदीकुटीलगामिनः तिष्ठन्त्यावृत्य पन्थानम् अथो दुःखतरं वनम् पतङ्गा वृश्चिकाकीटा दंशाश्च मशकैः सह बाधन्ते नित्यमबले सर्वं दुःखमतो वनम् द्रुमाकण्टकेनश्चैव कुशाकाशाश्च भामिनि वने व्याकुलशाखाग्रास्तेन दुःखमतो वनम् कायक्लेशाश्च बहवो भयानि विविधानि च अरण्यवासे वसतो दुःखमेव सदा वनम् क्रोधलोभौ विमोक्तव्यौ कर्तव्या तपसे मतिः न भेतव्यं च भेतव्ये दुःखं नित्यमतो वनम् तदलं ते वनं गत्वा क्षेमं न हि वनं तव विमृशन्निव पश्यामि बहुदोषकरं वनम् वनं तु नेतुं न कृतामतिर्यदा बभूवरामेन तदा महात्मना न तस्य सीतावचनं चकार तं ततो ब्रवीत् राममिदं सुदुःखिता इत्याशे श्रीमद्रामायणे वाल्मीकियादिकाव्ये अयोध्याकाण्डे अष्टाविंशः सर्गः